नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। गतकक्षायाम् अस्माभिः तृतीया तथा चतुर्थी तत्पुरुष समासः दृष्टः। तृतीया तथा द्वितीया इति अपि साधितः। द्वितीया मध्ये एकं मुख्यं सूत्रमासीत्, द्वितीया श्रितातीतपतितगतात्यस्ता प्राप्तापन्नैः। यदा श्रेत अतीत पतित एते शब्दाः उत्तरपदे भवन्ति तदा द्वितीयान्तं सुबन्तम् एतैः शब्दैः सह समस्यते, सः द्वितीया तत्पुरुष समासः इति उच्यते। तस्य उदाहरणानि अस्माभिः दृष्टानि आसन्। अत्र श्रित कृष्णं श्रितः कृष्णश्रितः, अतीतः ग्रामम् अथवा दुःखम् अतीतः दुःखातीतः। तद्वत् कूपं पतितः कूपपतितः, ग्रामं गतः ग्रामगतः, मार्गम् अत्यस्तः मार्गात्यस्तः, सुखं प्राप्तः सुखप्राप्तः, संशयम् आपन्नः संशयापन्नः। तद्वदेव अवगन्तव्यं ग्रामगामी ग्रामगमी, ओदन बुभुक्षुः ओदनं बुभुक्षुः ओदन बुभुक्षुः, ग्रामगामी ग्रामं गामी ग्रामगामी इत्यादिकं सर्वं ज्ञातव्यम्। ततः अग्रिमं सूत्रम् आसीत् तृतीया तत्कृतार्थेन गुणवचनेन। तृतीया अधुना समासकरणवेलायां यदा विग्रहवाक्ये तृतीयान्तं किमपि पदं वर्तते तत् तृतीयान्तं पदम् अन्येन सुबन्तेन सह समस्यते। उदाहरणार्थं शङ्कुलया खण्डः इति उदाहरणमस्ति। अत्र तृतीयान्तं पदं किमस्ति? शङ्कुलया। तत् शङ्कुलया पदं तस्य उपसर्जनसंज्ञा भवति। सूत्रमध्ये यत् प्रथमया निर्दिष्टमस्ति खलु तस्य उपसर्जनसंज्ञा प्रथमया निर्दिष्टं तृतीया इति पदम्। अधुना उदाहरणेषु यत्र यत्र तृतीयान्तं पदं भविष्यति तत्सर्वदा तस्य उपसर्जनसंज्ञायाः प्राक्प्रयोगः इति तस्य अर्थः। किन्तु तृतीया केन सुबन्तेन सह समस्यते? उच्यते तत्कृत अर्थेन तथा च गुणवचनेन समस्यते। तत्र अपरः शब्दः अपरं सुबन्तं कीदृशं भवेत्? तत्र गुणवचनान्तं भवेत्। नाम किं? यथा खण्डः, खण्डः इति विशिष्टः गुणविशिष्टः वर्तते, गुणविशिष्टपदं वचनमस्ति। तेन शङ्कुलया नाम छुरिकया अथवा इल्या यः खण्डितः वर्तते, खण्डितः अस्ति इति कृत्वा सः गुणविशेषः गुणवचनम् इति कृत्वा तत्र शङ्कुलया खण्ड इत्यस्य समासः शङ्कुला खण्डः। तद्वत् अर्थशब्देन सह अपि समासः भवति। अर्थः धनम् इति तस्य अर्थः। धान्येन अर्थः इति धान्यद्वारा यद् अर्थं लभते तद्धान्यार्थः इति उच्यते। चेत् किं किं स्मर्तव्यम् अत्र तृतीया विभक्तिमध्ये किञ्चित् पदं भविष्यति, तत्पदम् अन्येन सुबन्तेन सह समस्यते, किन्तु अन्यम् अपरं सुबन्तं कीदृशं भवेत्? तत्र किञ्चित् गुणवचनं भवेत्। तथैव तत्र अर्थ नाम वेल्थ इत्यस्मिन् अर्थे किञ्चित् पदं भवेत्, तत्र तृतीया तत्पुरुषसमासः भवेत्। धान्यार्थः विद्यार्थः धनार्थः इत्यादि सर्वं वयं साधयामः। तस्य एव उदाहरणम् अधीतम् एव आसीत्। शङ्कुला तृतीयविभक्तेः टा इत्यादिकं सर्वं साधितमासीत्। द्वितीयम् उदाहरणम् अर्थ इति शब्देन उदाहरणं दत्तमासीत्। धान्यार्थः पुण्यार्थः वसनार्थः इत्यादिकं सर्वम्। कर्तृकरणे कृता बहुलम् इति अपरम् उदाहरणं सूत्रम् अस्ति। कर्तृकरणे इति मया सप्तमी इति उक्तमासीत्, किन्तु अत्र द्वितीया इति उक्तमासीत् इति मन्ये, किन्तु अत्र सप्तमी एकवचनं भासते। किञ्चित् एकवारं पुनः पश्यामि।
सप्तमी एकवचनं वर्तते। क्षम्यताम्। अर्थः कः? कर्तृकरणे नाम कर्तरी करणे च तृतीया तृतीया यद्भवति, तृतीयान्तं पदं यद्भवति तत्पदं कृदन्तेन अन्येन सुबन्तेन समस्यते, किन्तु अन्यत् सुबन्तं कीदृशं भवेत्? कृदन्त भवेत्। कृदन्तेपि अत्र मुख्यत्वेन त प्रत्ययान्त भवेत्। त प्रत्यय भवन्तः जानन्ति एव, गतः, खादितः, पीतः, तादृशं किञ्चित् कृदन्त सुबन्तं तत्र भवेत्। तृतीया विभक्तिमध्ये एकं पदं भवेत्। तत् तृतीयान्तं पदं कस्मिन् अर्थे? कर्तरि अर्थे भवेत् अथवा करणार्थे भवेत्। अपरं यत् सुबन्तं भवति तत् कीदृशं भवेत्? कृदन्तं भवेत्। तस्य उदाहरणम् एकमेकम् उदाहरणं पश्यामः। कर्तरि अर्थे तत्र उदाहरणमस्ति हरिणा त्रातः। त्रातः इति कृदन्तम् अस्ति, कृदन्तमध्ये अपि क्त प्रत्ययान्तम् अस्ति। कंडीशन एवं कर्तरि अर्थे या तृतीया वर्तते तत् तृतीयान्तं सुबन्तम् अपरेण सुबन्तेन समस्यते, किन्तु अपरं सुबन्तं कीदृशं भवेत्? कृदन्तेन सुबन्तेन सह अथवा क्त प्रत्ययान्तेन कृदन्तेन सह समस्यते। विकल्पेन, बहुलमिति तत्र विकल्पेन समस्यते। उदाहरणं किं? हरिणात्रातः ता इति विभक्तेः लोपः भविष्यति, सु इति प्रत्ययस्य अपि लोपः भवति, हरित्रात इति अवशिष्यते, पुनः स्वादि उत्पत्तिः अवशिष्यते हरित्रातः इति। एतत्तु अभूत् कर्तरी अर्थे। करणार्थे यत् तृतीयान्तं पदम् अस्ति, उदाहरणं किं? नखैः भिन्नः। अत्र नखैः इति कर्तृवाचकं नास्ति, करणवाचकम् अस्ति। नखों के द्वारा अथवा थ्रू नेल्स और बाय नेल्स। नखैः भिन्नं, भिन्न इति भिद् इति धातोः उक्त प्रत्ययान्तं रूपम् अस्ति भिन्नः, कृदन्तं वर्तते। करणार्थक तृतीयान्तं यत् पदम् अस्ति नखैः तद् पदं कृदन्तेन यत् भिन्न इति पदम् अस्ति, कृदन्तम् अस्ति, कृत प्रत्ययान्तम् अस्ति, तेन समस्यते। रूपं किं भविष्यति? नखभिन्नः। अधुना अत्र पुनः उच्यते कृद् ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं। गति इति संज्ञा कस्य भवति? प्रादि भवन्तः जानन्ति, प्र परा अप सम, तस्य अपरा अपि एका संज्ञा अस्ति, गतिसंज्ञा। अधुना गतिसंज्ञक कश्चन पदं किञ्चित् पदं यदि पूर्वम् अस्ति, कृत् प्रत्ययस्य पूर्वम् अस्ति, तत्रापि तस्य ग्रहणं कर्तव्यं। तस्य कृते अस्माभिः एतद् दृष्टम् आसीत् न अत्र किं? नख नाम नखैः इति एकं पदमस्ति, तृतीयान्तम् अस्ति। सूत्रमध्ये तैः किम् उक्तमासीत्? कृता नाम कृदन्तेन समस्यते। अत्र कृदन्तं पदं भिन्न इति कृदन्तं पदम् अस्ति, किन्तु तस्मात् प्राक् निस् अथवा निर् यत् वर्तते तद् गतिसंज्ञा तस्य वर्तते। अधुना मध्ये एव गतिसंज्ञा स्थापिता इति कृत्वा साक्षात् भिन्न इति पदं नास्ति, निर्भिन्न इति पदमस्ति। यत् सूत्रेण तु तत्र समासः न भवति इति कृत्वा वार्तिककाराः वदन्ति यदि तत्र गतिसंज्ञक किमपि पदं वर्तते मध्ये एव तदापि तत्र तस्य ग्रहणं कर्तव्यम् इति कृत्वा अत्रापि समासः कर्तुं शक्यते। नखैः भिन्नः निर्भिन्नः नख निर्भिन्नः इति वदामः। समासः कथं? नख प्लस तृतीयान्तं बहुवचनं भिस् इति प्रत्ययः, ततः निर् इति गतिसंज्ञक शब्दः, तथा भिन्न इति कृदन्त शब्दः, प्रथमा विभक्ति एकवचनम् अस्ति सु इति स्थितिः आसीत्। तत्र पुनः किं भविष्यति? अनेन कर्तृकरणे कृता बहुलम् अनेन समासः न प्राप्नोति, समासः एव न करणीयः। कस्मात्? मध्ये एव निर् इति शब्दः इति कृत्वा तत्र समस्यायाः परिहारः कथं? वार्तिककाराः आगच्छन्ति, किञ्चित् ऐड् कुर्वन्ति। ते वदन्ति गतिकारकपूर्वस्यापि ग्रहणम् अत्र कर्तव्यं। कृत् इति कृता इति यदा सूत्रकाराः वदन्ति, वार्तिककाराः वदन्ति कृत् इति वदनेन, कृत् इति कथनेन तत्र गति
संज्ञकपूर्वस्य कृद्ग्रहणं कुर्मः। अधुना तेन वार्तिकेन अधुना अत्र समासः भवति, नखैः भिन्नः निर्भिन्नः नखनिर्भिन्नः इति साधितमासीत्। चतुर्थी तत्पुरुष समासं प्रति अस्माभिः गतिः आसीत्। चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः। अधुना पुनः पुनः यत्र यत्र प्रथमा निर्दिष्टं पदमस्ति तत्र अस्माभिः जागरूको भाव्यं, जागरूकैः भाव्यम्। अत्र चतुर्थी तदर्थार्थ बलिहित रक्षितैः इति पदं वर्तते। पदद्वयात्मकम् इदं सूत्रं। प्रथमं पदमस्ति चतुर्थी, द्वितीयं पदमस्ति तदर्थार्थ बलिसुखहित रक्षितैः। पदद्वये मध्येपि प्रथमान्तं पदं किम् अस्ति? चतुर्थी। नाम किम्? अत्र समासकरणवेलायां चतुर्थीमध्ये यत् पदमस्ति तत्पदम् अन्येन सुबन्तेन सह समस्यते, किन्तु अन्य सुबन्तं यत् पदमस्ति तेषु कस्मिन् अर्थे तदस्ति तद् ज्ञातव्यं। तदर्थ तत्र तादृशः कश्चन अर्थः भवेत् यत्र प्रकृतिविकृतिभावः अस्ति, कास् एण्ड् इफेक्ट् वर्तते। अर्थ, अर्थ मीन्स् for something, that another word. Bali means sacrifice, hita means good, sukha means happiness or sukham, and rakshita means protected, kept. So in this meaning chaturthyanta padam will be compounded, right? So let's see. Hita ityasya salutary iti arthah pradatti, sukham pleasure. Example we'll see. तत्र प्रथमं चतुर्थी तदर्थ इति शब्दः उपयुक्तः। तदर्थ। अधुना तदर्थ इत्यस्य कः अर्थः? तदर्थ इति शब्देन प्रकृति विकृति भावः इष्टः, प्रकृति विकृति भावः एव इष्टः इति वदन्ति वार्तिककाराः। नाम किं? तदर्थ नाम तस्य अर्थ इति पदं तत्र स्वीकुर्मः। तस्मै अर्थः, तस्य, फॉर समथिंग। फॉर एग्जांपल दे गिव यूपाय दारु इति फेमस एग्जांपल, अथवा कुंडलाय हिरण्यम इति समीचीनम् उदाहरणमस्ति। तत्र हिरण्यम् अस्ति, हिरण्यं किम् अस्ति? कॉज वर्तते। कस्य कृते? कुंडलाय, यत् इयरिंग क्रियते निर्मीयते तस्य कृते कॉज किं वर्तते इति चेत् कुंडल। चेत् कुंडलाय हिरण्यम्, अत्र प्रकृति विकृति भावः अस्ति। यत्र यत्र प्रकृति विकृति भावः तत्र चतुर्थी तत्पुरुष समासः। कुंडलाय हिरण्यम्। अधुना अत्र हिरण्य इति पदं पूर्वं भवेत् वा कुंडलाय इति पदं पूर्वं भवेत्? कुंडलाय। किमर्थं कुंडलाय? यतोहि कुंडलाय इति पदं कस्यां विभक्तो वर्तते? चतुर्थी विभक्ति मध्ये वर्तते। चतुर्थी मध्ये वर्तते इति कृत्वा तत् प्राक् तस्य प्रयोगः। कस्मात्? चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः। अत्र प्रथमा निर्दिष्टं पदं चतुर्थी अस्ति इति कृत्वा चतुर्थ्यन्तं यत् किमपि पदं भविष्यति तत्पदं सर्वदा तस्य उपसर्जन संज्ञा, उपसर्जनं प्राक् इत्यनेन पूर्वप्रयोगः। अधुना प्राक् प्रयोगः कृतः। विभक्ति प्रत्ययानां सुको धातु प्रातिपदिकयोः लुक्, अनेन लुक् भविष्यति। अवशिष्यते किं? कुंडल हिरण्य। तत्सर्वं साधयामश्चेत् कुंडल हिरण्यम् इति रूपं तस्य साध्यते। तथैव वार्तिककाराः प्रति उदाहरणम् अत्र दत्तवन्तः। ते वदन्ति प्रकृति विकृति भावः एव इष्टः। यदि प्रकृति विकृति भावः तत्र न दृश्यते चेत् तत्र चतुर्थी तत्पुरुष समासः न कर्तव्यः। कस्मात्? रन्धनाय स्थाली। रन्धन इत्यस्य अर्थः भवति, अस्माकं मराठी भाषायां रान्धने इति शब्दः आसीत्, अस्मात् एव शब्दात् निर्मितः। रान्धने मीन्स फॉर कुकिंग एक्चुअली। nowadays nobody uses, but in our villages still they use रांधणे। आज काय रांधलं ते म्हणतात रंधनम, कुकिंग। Sorry, in Gujarati it's called randhu, so it is very much in use. अच्छा अच्छा। रंधनाय, for cooking purpose। स्थाली, स्थाली here can be taken as patra,
पात्रविशेषम् अथवा यत्र कुत्रापि स्वयं पाकः क्रियते यस्मिन् भाजने भाण्डे तद् भाण्डं तत् पात्रं तत् स्थाली शब्देन उच्यते. So here sthali is not cause actually. There is no prakriti vikruti. Cause and effect, it is not there. That's how we cannot do Chaturthi Tatpurusha Samasa there. Otherwise there would be Rupam Randhana Sthali. We will never see the example Randhana Sthali. Why? Sthali is not effect of cooking. Or cooking is not effect of thali. Both way we can take. There is no prakriti vikruti bhavah इति कृत्वा तत्र चतुर्थी तदर्थ शब्देन अत्र समासः कर्तुं न शक्यः इति अर्थः. अधुना द्वितीयः शब्दः आसीत् तदर्थ अर्थ. तदर्थ इति शब्देन प्रकृति विकृति भावः स्वीकृतः. अर्थ शब्देन किं स्वीकुर्मः इति चेत् तत्र अपरं वार्तिकम् अस्ति. अर्थेन नित्यसमासो विशेषलिङ्गता च वक्तव्यम् इति तस्य अधुना अत्र अर्थः द्रष्टव्यः. अर्थः means for something, a purpose, to show us a purpose. Always we use artha shabda in whenever we were learning chaturthi karakam, sampradana karakam. तत्र अयं विषयः अस्माभिः टच कृतः एव. स्नानार्थं स्नानाय इदम् इत्यादिकं सर्वं साधितमस्ति. तदेव अत्र समासे अपि तथैव उपयोगः. किन्तु अर्थशब्देन यदा समासः भवति तदा अर्थशब्दः कस्मिन् लिङ्गे अस्ति तद् ध्यातव्यम्. यदि पुल्लिङ्गे अस्ति चेत् अर्थः इति तत्र भवति. यदि स्त्रीलिङ्गे अस्ति चेत् अर्था इति भवति. नपुंसकम् अस्ति चेत् अर्थम् इति साधयामः. अर्थशब्देन एवं समासः भवति इति वार्तिककाराः वदन्ति कि विशेषलिङ्गता तत्र ज्ञातव्यं वक्तव्यं. फॉर एग्जाम्पल दे गिव द फर्स्ट एग्जाम्पल द्विजार्थः सुपः. सुपः इति शब्दः पुल्लिङ्गे अस्ति. अधुना द्विजाय अर्थः अर्थ इत्यस्य शब्दः फॉर द्विज इति कुर्मः. फॉर द्विज द soup is made, milk for the soup for the sake of brahmana. When we want to say dvijaya supah, we will just add artha shabda along with dvija. So dvija plus artha. Now what linga we need to put, whether pullinga, strilinga or napusaklinga, it depends upon the word supah. Supah is in pullinga, so you need to add pullinga pratyaya, subanta pratyaya along with artha shabda after making a samasa. For example, dvijaya artah. Dvijaya iti chaturtyantam. Suvajantabhyam is nge. Nge iti chaturtyanta pratyaya vartate. Dvija nge artha sup iti sthiti vartate. केन भवति अयं समासः चतुर्थी तदर्थार्थ बलीते सुरक्षितैः अनेन सूत्रेण भवति. ततः किं कर्तव्यं? सुबन्त प्रत्ययानां लोपः. तत्र उपसर्जन इत्यादिकं भवन्तः जानन्ति एव. तदनन्तरं सुपो धातु प्रातिपदिकयोः इत्यनेन सुबन्त प्रत्ययानां लोपः. किम् अवशिष्यते? द्विज अर्थ इति अवशिष्यते. सन्धि कुर्मः द्विजार्थ इति अवशिष्यते. अधुना यदा स्वादि उत्पत्तिः भवति, स्वादि नाम सु औजस् अमौचस् यत्किमपि योजयामः तत् कस्मिन् लिङ्गे योजयामः तस्य कृते इदं वार्तिकं विशेषलिङ्गता च वक्तव्यम् इति वदन्ति. अनेन सूपः इति पुल्लिङ्गे अस्ति इति कृत्वा पुल्लिङ्गे ये प्रत्ययाः आगच्छन्ति तान् प्रत्ययान् वयम् अत्र योजयामः. चेत् पुल्लिङ्गे रामवद् रूपं द्विजार्थः इति. स्त्रीलिङ्गे रमावत् कुर्मः. रमा रमे रमः द्विजार्था. यवागु इति स्त्रीलिङ्गशब्दः. गुरुवल् इति तस्य अर्थः. पयः इति मिल्क् नपुंसकलिङ्गशब्द. दुग्धम् इति नपुंसकलिङ्गशब्दं. द्विजार्थं दुग्धं. द्विजार्थं पयः इति तस्य अर्थः. अधुना अत्र तदर्थ अर्थ इति शब्दाः दृष्टाः. अधुना अवशिष्टाः किं? बलि, हित, सुख, रक्षित इति शब्दाः वर्तन्ते खलु. एतैः सह साक्षात् चतुर्थी सुबन्तं पदं तत्र योजयामः. उदाहरणं दीयते बलि इति शब्दस्य. महाराज कुबेर बलि. अत्र कुबेर बलि इति शब्देन कुबेरस्य बलि इति कुर्मः वा? न, कुबेराय बलि इति कुर्मः.
कुबेराय अथवा बलि इति शब्दः कुबेर इति शब्देन समस्यते। चतुर्थी विभक्त्यन्तं यत् सुबन्तप्रत्ययः अस्ति सः प्रत्ययः लुप्यते बाय सुपो धातु प्रातिपदिकयोः। अवशिष्यते किं महाराज बलि, पुनः पुल्लिंग सु इति उत्पत्तिः, ऋत्व विसर्गो भवति ससुजुषरुः खरवसानयोर्विसर्जनीयः महाराज बलिः। तथैव कुबेर बलिः महाराज बलिः। हित इति शब्दः नपुंसकलिङ्गे वर्तते। हितं गोहितम् अश्वहितं गोसुखम् इति तस्य उदाहरणम्। अन्यदुदाहरणमस्ति गोरक्षितं, केप्ट् और प्रोटेक्टेड फॉर काउज। अत्र फॉर इति शब्दस्य सर्वत्र प्रयोगः। सैक्रिफाइस फॉर कुबेर, सैक्रिफाइस फॉर महाराज। हितं हितं मीन्स गुड फॉर गो, गो इत्यस्य उभयता अर्थः, काउ इति अपि अर्थः, वृषभः इति अपि अर्थः भवति गो शब्दस्य। चित् उभयता तस्य उपयोगः अस्ति। अत्र चतुर्थी समासः समाप्यते। अधुना पंचमी बहु सरलम् अस्ति, एतत् साधयामः। पंचमी भयेन इति सूत्रम् अस्ति। द्विपदात्मकम् इदं सूत्रम्। अस्मिन् सूत्रे पंचमी इति पदं प्रथमा निर्दिष्टं वर्तते, तथा भयेन इति तृतीयान्तं पदं वर्तते। नाम किम्? अर्थः कथं कुर्मः? अर्थः न प्रदत्तः, किन्तु अर्थः साधयितुं शक्यते। पंचमी विभक्त्यन्तं यत् पदमस्ति तत् भय शब्देन सह तस्य समासः भवति। भयेन समस्यते इति अर्थः। अस्तु, उदाहरणं किं? चोराद्भयं चोरभयम्। अधुना भय शब्दः पूर्वं भवेत् उत चोरात् इति शब्दः, चोर शब्दः पूर्वं भवेत्। तस्य कृते सूत्रं द्रष्टव्यं। सूत्रमध्ये प्रथमानिर्दिष्टं पंचमी इति पदं वर्तते। नाम किं? पंचमी विभक्ति मध्ये यत् किमपि पदं भविष्यति तत्पदं तस्य पदस्य उपसर्जन संज्ञा भवति। प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण। अधुना चोरात् इति पंचम्यन्तं पदमस्ति इति कृत्वा तस्य उपसर्जन संज्ञा अस्ति। उपसर्जन संज्ञायाः फलं किं? प्राक् प्रयोगः। तस्य प्रयोगः पूर्वं भविष्यति समस्तपदे। अधुना रूपम् एवं भविष्यति। चोरात् तत् पंचमी विभक्तेः सुबन्त प्रत्ययः वर्तते ङसि। तथा भयं वस्तुतः भय इति भवेत्। भय प्लस्सु, अत्र सर्वत्रपि भय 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 इति शब्दः भवेत्। भय प्लस्सु इति स्थितिः वर्तते। पंचमी भयेन इत्यनेन समासः भवति। ततः प्रथमानिर्दिष्टम् समास उपसर्जनं पूर्वम् अनेन चोर इति पदं पूर्वं भवेत्, तद् जातम्। ततः सुपो धातु प्रातिपदिकयोः अनेन ङसि तथा सु इति प्रत्ययस्य लोपः। अवशिष्यते किं? चोर भय इति अवशिष्यते। पुनः तत्र स्वादि उत्पत्तिः भवति। स्वौ जस्मौ चष्टाभ्यां बिस्गेभ्यां बेस्गसिभ्यां बेस्गसो सांज्ञो स्युप् इति सर्वेषां तत्र उत्पत्तिः भवति। तत्र प्रथमा विभक्ति एकवचनम् अपेक्षितं चेत् सु इति प्रत्ययं योजयामः। चोरभय प्लस् सु। अधुना अत्र नपुंसकलिङ्गं साधयामः इति कृत्वा नपुंसकलिङ्गे यथा वनं वने वनानि इति रूपं भवति तद्वद् अत्रापि कर्तव्यं। तस्य कृते एकं सूत्रं वर्तते। अतो अम् अकारान्तशब्दात् अम् इति प्रत्ययो भवति। वन इति अकारान्तशब्दः इति कृत्वा तत्र अम् इति प्रत्ययं योजयामः। तद्वद् अत्रापि भय इति शब्दः नपुंसकलिङ्गे, तत्र अम् इति प्रत्ययं योजयामः। रूपं भवति चोरभय प्लस् अम् इति स्थितिः वर्तते। अधुना पुनः एकं सूत्रं पूर्वमेव अस्माभिः ज्ञातम्। अमि पूर्वं नाम किम्? अम् प्रत्यये परे सति पूर्वरूपः भवति। पूर्वरूपं क्रियते चेत् चोरभयम् इति रूपं साध्यते। जातं पंचमी तत्पुरुषः समाप्तः। वार्तिककाराः किञ्चित् ऐड् कुर्वन्ति। वार्तिककाराः वदन्ति भय भीत भीति भीः भी भी शॉर्ट अपि दीर्घः अपि तत्र शब्दः। भयः भीत भीति भीः भीः। भी मध्ये दीर्घ मध्ये तत्र विसर्ग नास्ति, क्षम्यतां। भी भीः इति वाच्यं। भय इति शब्देन सह एते शब्दाः अपि प्रयोक्तव्याः इति तस्य अर्थः। उदाहरणं किम्?
चोरभयं तत् रूपं साधितं। तथैव भीत इति शब्देन सह वृक भीतः नाम किं? वृकात् भीतः वृकभीतः इति। भीतिः वृकभीतिः उदाहरणानि समानानि प्रदीयन्ते, अर्थः समानः, वृकभीतिः वृकभीः इति। तथैव अपरम् उदाहरणं दस्यु इत्यस्य अर्थः भवति रॉबर। दस्युभ्यः भयं दस्युभ्यम्। अत्र प्रसिद्धः इति भर्तृहरेः अयं श्लोकः वर्तते। भर्तृहरेः एव इति मन्ये, वैराग्यशतके कदाचित् स्यात्, नीतिशतके नीतिशतके नास्ति, वैराग्यशतके एव आगच्छति। श्लोकः बहु साधु, तत्र सर्वत्र पञ्चमी तत्पुरुषसमासस्य उदाहरणानि प्रदत्तानि। भोगे रोगभयं कुले च्युतिभयं वित्ते नृपालाद्भयं माने दैन्यभयं बले रिपुभयं रूपे जराया भयं शास्त्रे वादिभयं गुणे खलभयं काये कृतान्ताद्भयं सर्वं वस्तु भयान्वितं भुवि नृणां वैराग्यमेवाभयं वैराग्यमेवाभयं। राजा भर्तृहरि वदति, भवन्तः तेषां कथां जानन्ति खलु? भर्तृहरेः, भर्तृहरिः इति नाम अस्माकं देशस्य महान् राजा अभूत्। सः वैयाकरणः अपि महान् वैयाकरणः। वाक्यपदीयम् इति क्लिष्टं ग्रन्थं तेन लिखितः, क्लिष्टः ग्रन्थः सः लिखितवान्। क्षम्यतां, मया उभयत्र दोषः कृतः। क्लिष्टं ग्रन्थं सः लिखितवान्, क्लिष्टः ग्रन्थः तेन लिखितः। तत्र किं भवति, तस्य या राणी महिषी या अस्ति अथवा आसीत्, तस्यां महिष्यां भव्यप्रीतिः आसीत्। नाम महिषी एव तस्य कृते सर्वम् इति तस्य आसीत् स्थितिः। एकवदा तस्य नगरे कश्चन यतिः तत्र आगच्छति। सः राज्ञे फलं प्रददाति, वदति च, ओ राजन्, यदि भवान् इदं फलं खादसि चेत् बहु कालपर्यन्तं, दीर्घकालपर्यन्तं भवान् जीविष्यति इति सः वदति। तदा राजा चिन्तयति, अहं जीविष्यामि चेत् किं? मह्यं यः पुरुषः अथवा या स्त्री या महिषी रोचते तस्मै अथवा तस्यै इदं फलं दास्यामि इति कृत्वा तत् फलं स्वीकरोति। तत् फलं सः महिष्यै प्रददाति। महिषी तत्र दुर्भाग्यवशात् महिष्याः प्रीतिः राजनी नासीत्। तस्याः प्रीतिः तु तत्र यः अश्वपालकः भवति तस्मिन् अश्वपालके सा स्निह्यति स्म। सा अपि चिन्तयति, इदं फलम् अहं किमर्थं खादिष्यामि, इदं फलं स्वीकृत्य अहं तस्मै दास्यामि। अधुना सा तत्र गच्छति, तस्मै ददाति अपि, किन्तु सः स्वीकरोति, अश्वपालकफलं स्वीकरोति। अनन्तरं यदा महिषी प्रत्यागच्छति तदा सः फलं स्वीकृत्य चिन्तयति, किमर्थम् अहम् इदं फलं खादामि, मम प्रीतिः यस्याम् उपरि तस्यै इदं फलं दास्यामि। तस्याः दुर्भाग्यवशात् महिषी मध्ये प्रीतिः नासीत्। तत्र राजप्रासादे या दासी आसीत् तस्य प्रीतिः तस्यां दासी मध्ये आसीत् इति कृत्वा तत् फलं स्वीकृत्य सः दासीं प्रददाति, दास्यै प्रददाति। अधुना दासी तत् फलं पश्यति, चिन्तयति, अस्माकं देशस्य महान् राजा वर्तते भर्तृहरि, यदि सः इदं फलं खादिष्यति चेत् सः बहुकालपर्यन्तं जीविष्यति, अस्मान् तस्य प्रजां सुखेन पालयिष्यति इति चिन्तयित्वा तत् फलं स्वीकृत्य दासी भर्तृहरिसकाशे गच्छति। भर्तृहरि यदा तत् फलं पश्यति तदा किञ्चित् कालपर्यन्तं सः मूर्छितः एव, अरे कस्मात् अयम्। अनन्तरं यदा सः पृच्छति, दासी वदति, मह्यम् अयं पुरुषः दत्तवान्। पुरुषः उक्तवान्, मह्यं राणी दत्तवती इति। यदा राणीं सः आह्वयति, महिषीं सः आह्वयति, तदा महिषी तत्र वदति, मम सम्यक् प्रीतिः अथवा यादृशी प्रीतिः तव अस्ति मम उपरि, तादृशी प्रीतिः मम नास्ति। अनन्तरं सः
सः प्रसङ्गम् अवगम्य तावत् वैराग्यं तस्य मनसि जायते। सः वदति, यां चिन्तयामि सततं, यां महिषीम् अहं सततं चिन्तयामि, मयि सा विरक्ता, सा मयि विरक्ता वर्तते, तस्याः प्रीतिः एव नास्ति। किन्तु दौर्भाग्यवशात् पुनः यां चिन्तयामि सततं मयि सा विरक्ता, सा अपि अन्यम् इच्छति, सा महिषी अपरं पुरुषम् इच्छति। पुनः दौर्भाग्यं, सः जनः अपि अन्यसक्तः, अन्यस्मिन् सक्तः वर्तते। अस्मत् कृते च परितुष्यति काचिदन्या, मम कृते कश्चित् अन्या स्त्री दासी अपि परितुष्यति। धिक्तां च, नाम महिष्यम् अपि धिक्तां च, तं च, यः अश्वपालकः अस्ति तं च धिक्, तथा मदनं नाम यः पुरुषः वर्तते तम् अपि धिक्, मां च, मम अपि धिक्कारः एव। धिक्ताञ्च तञ्च मदनञ्च इमां च मां च इति कृत्वा वैराग्यं तस्य मनसि उत्पद्यते। सः ततः गत्वा वैराग्यशतकम् इति, यः साधकः भवति वेदान्तसाधकः, तेन वैराग्यशतकम् अवश्यं पठनीयं। तेन इतोपि शृङ्गारशतकम् इति अपि रचितं। नीतिशतकम् इति सर्वेपि जानन्ति, तदपि द्रष्टव्यं, तद् बहु साधु वर्तते। वैराग्यशतकं तु अवश्यं पठनीयं। तत्र अयं श्लोकः वर्तते। अधुना भवन्तः पञ्चमी विभक्त्यन्तं यत्किमपि वर्तते तत् साधयामः, कथं कथं भवति अर्थं भवन्तः अधुना प्रतिपादयितुं शक्नुवन्ति। वदन्तु। भोगे रोगभयं नाम किम्? रोगात् भयं वा? रोगात् भयं, रोगभयं। किन्तु भोगे रोगभयं सर्वदा वर्तते। यः भोगासक्तपुरुषः, तस्मिन् पुरुषे इदं भयं वर्तते। कीदृशं भयम्? कस्मात् भयं? रोगभयम्। अहं रोगी न भविष्यामि, अहं रोगी वा भविष्यामि इति चिन्तनं सर्वदा भवति। अस्तु, पुनः कुले च्युतिभयम् इत्यस्य अर्थः नष्ट, मतलब कुलाचा नाश। कुलवान् पुरुषः स सर्वदा चिन्तयति अस्माकं कुलस्य यत् श्रेष्ठत्व वर्तते तत् कस्यचित् कारणेन अथवा केनचित् कारणेन तत् नष्टतां न सम्पादयेत्, नष्टतां न प्राप्नुयात् इति चिन्तनं सर्वदा भवति। च्युतिः न स्यात्, कुलश्च्युतिः न स्यात् इति। कुलच्युति, च्युतिभयं। वित्ते नृपालाद्भयम् इत्यस्य अर्थः राजा, राज्ञः भयं भवति। राज्ञः इति पञ्चम्यन्तम्, अथवा नृपालात्, नृपाल इति शब्दः भवति। यः नृणां पालनं करोति सः नृपालः। नृपालात् भयं भवति। वित्ते नृपालात् भयं। माने, यः मानी पुरुषः वर्तते, माने दैन्यभयम्, अहं दैन्यं न प्राप्नुयाम् इति चिन्तनं सर्वदा भवति। दैन्याद् भयं, दैन्यभयं। नृपालाद् भयम्, अत्रापि नृपालभयम् इति कर्तुं शक्यते, किन्तु अत्र न कृतं। कस्मात् न कृतं? विकल्पेन अत्र समासः भवति। कर्तुमपि शक्यते, किन्तु क्रियते चेत् तत्र पादपूर्ति न भविष्यति इति कृत्वा अत्र न साधितं। माने दैन्यभयम् अत्र साधितं। बले रिपुभयं। बल इति शब्दस्य पावर्, शक्ति इति अर्थः भवति, अथवा सैन्यम् इति अपि अर्थः। सैन्ये रिपुभयं भवति, अथवा बलवान् यः भवति सः अपि तस्य भयं तु वर्तते एव, शत्रुभ्यः भयं वर्तते। रूपे जरायाः भयं। यः रूपवान् अस्ति तस्य मनसि सर्वदा एव भयं। कस्य? जरायाः भयं। शास्त्रे वादिभयं, शास्त्रे वादिभयं वर्तते। वादिभ्यः भयं। वादिप्रतिवादिभ्यां निर्णीतः अर्थः सिद्धान्तशब्देन उच्यते। शास्त्रे वादिभयं। तत्र यः शास्त्री वर्तते, यः शास्त्रं जानाति, स सर्वदा चिन्तयति अस्माभिः प्रतिपादितः अयं सिद्धान्तः कदापि अन्यैः
शास्त्रकारैः कदापि खण्डितः न स्यात् इति चिन्तनं सर्वदा भवति। वादिभयं, वादिभ्यः भयम् अथवा वादी इति शब्दः खलु, वादिनः भयं। गुणे खलभयं, गुणवान् यः भवति अथवा गुणवती पुरुषे खलभयं भवति। खलसकाशात् यदि गच्छामः चेत् तत्र संगति संगदोषाः इति भवन्ति खलु। यस्यां संगतौ वयं वसामः तादृशाः संस्काराः अस्माकं मनसि जायन्ते, खलभयं भवति। कृतान्ताद् भयं, काये कृतान्ताद् भयं, काया शरीरे कृतान्ताद् भयम् उद्भवति, यमभयम् अथवा कृतान्तभयम् इति। सर्वं वस्तु भयान्वितम्, अस्मिन् संसारे, अस्मिन् भुवि, अस्यां भुवि सर्वं भयान्वितं। भवन्तः पश्यन्तु, किमपि तादृशी किमपि वस्तु अस्ति वा यत्र भयमेव नास्ति? किमपि स्वीकुर्वन्तु, भयं तु अस्ति एव। सर्वं वस्तु भयान्वितं, किन्तु वाट् इस् अभयं? वैराग्यम् एव अभयं, वैराग्यम् एव अभयं वर्तते। अत्र पंचमी तत्पुरुषो न समाप्त, इतोपि एकं सूत्रमस्ति, निमेषद्वयमस्ति, साधयामः। स्तोकान्तिक दूरार्थकृच्छ्राणिक्तेन, अस्य सरलः अस्ति। स्तोकार्थक नाम स्वल्प अर्थक, समीपार्थक, दूरार्थक, तत्र कृच्छ इति शब्दाः यदा यदा भवन्ति तत्र पंचम्यन्तं सुबन्तम् एतैः सुबन्तैः सह समस्यते इति अर्थः। पंचमी इति पदेन पंचम्यन्तं यत्किमपि पदं वर्तते तत्र एतैः शब्दैः सह साक्षात् समस्यते इति तत्र अर्थः भवति। रूपं पश्यामः, स्तोकान् मुक्तः, स्तोक इति शब्दस्य अर्थः भवति अ लिटल डिस्टेंस। मुक्तः मीन्स रिलीज, लूज्ड। स्तोकान् मुक्तः, स्तोकान् मुक्तः इति एव समासः, तत्र स्तोक मुक्तः इति न भवति। तस्मात् तत्र एकं वार्तिकम् अत्र भवति। वार्तिकं भवति पंचम्या स्तोकादिभ्यः। अनेन किं भवति? अलुक् उत्तरपदे अलुक् भवति, लुक् न भवति, लोपः न भवति। अनेन सूत्रेण किं करणीयं? लोपः एव न करणीयं पंचमी विभक्तेः। स्थितिः कीदृशी आसीत् एकवारं वदामि। इमानि उदाहरणानि सन्ति, एकम् उदाहरणम् अहं वदामि, अन्यानि उदाहरणानि भवन्तः साधयन्तु। उदाहरणमस्ति स्तोकान् मुक्तः। अधुना उपसर्जनसंज्ञा कस्य भवति जानन्ति एव। पंचमी स्तोकान्तिक दुरार्थकृष्णानि क्तेन, अत्र पंचमी पदं योजयामः। पंचमी प्रथमा निर्दिष्टं वर्तते, प्रथमा निर्दिष्टस्य उपसर्जनसंज्ञा अस्ति इति कृत्वा तस्य प्राक्प्रयोगः। एवं जातम्। अधुना किं कुर्मः? पंचमी विभक्त्यन्तं यत् पदमस्ति अपरेण सुबन्तेन सह समस्यते। अधुना मुक्त इति पदमस्ति, अस्य समासः भवति। समासे किं भवति? सुपो धातु प्रातिपदिकयोः लुक् प्राप्नोति, ङसि तथा सु इत्यस्य लोपः भवति, प्राप्नोति। प्राप्ते सति अग्रिमं सूत्रमस्ति पंचम्या स्तोकादिभ्यः। अनेन सूत्रेण तत्र लोपः न करणीयः। लोपः न करणीयः चेत् किम् अवशिष्यते? स्तोक ङसि मुक्त इति पदम् अवशिष्यते। पंचमी ङसि प्रत्ययस्य लोपः न चेत् किं? स्तोकङसि इति स्थितिः आसीत्। ङसि इत्यस्य स्थाने तत्र अकारान्तशब्दात् ताङसि गसामिना